श्री गुरुभ्यो नमः। स्वागतं सर्वेभ्यः। साहित्यदर्पणस्य पाठः अनुवर्तते। तिस्रः शब्दस्य शक्तयः इत्युक्त्वा विश्वनाथः अभिधां लक्षणां व्यञ्जनां च शब्दशक्तित्वेन प्रतिपादयति साहित्यदर्पणे। तत्र प्रथम शब्दव्यापारः भवति अभिधा, द्वितीया शब्दवृत्तिर्भवति लक्षणा, पुनः तत्रैव तात्पर्यवृत्तिः इति मीमांसकानां भाट्टमीमांसकानां मतमपि तत्र किञ्चित् उक्तमस्ति। तदनन्तरं व्यञ्जना। तत्र अभिधायाः विषये लक्षणायाः विषये च अस्माभिः पूर्वमेव दृष्टमस्ति। व्यञ्जनावृत्तिमिदानीं किञ्चित् अवलोकयामः। विरतासु अभिधाद्यासु ययार्थो बोध्यते अपरः सा शक्तिः व्यञ्जना नाम शब्दस्य अर्थादिकस्य च। विरतासु अभिधाद्यासु, अभिधाद्याः नाम अभिधा, लक्षणा, तात्पर्याख्यावृत्तिश्च। एतासु शब्दवृत्तिषु विरतासु यया शब्दशक्त्या अपरः अर्थः बोध्यते, अन्यः कश्चन अर्थः बोध्यते। काव्येषु कवेः विवक्षितः अर्थः, यः अर्थः अभिधया लक्षणया तात्पर्येण च ज्ञातुं न शक्यते, तादृशः अपरः अर्थः यया शब्दशक्त्या बोध्यते सा शक्तिः व्यञ्जना इत्युच्यते। शब्दस्यापि भवति, अर्थादीनामपि भवति। व्यञ्जनावृत्तिः शाब्दी व्यञ्जना इत्यपि भवति, आर्थी व्यञ्जना इत्यपि भवति। अत एव शब्दस्य अर्थादिकस्य च इति उक्तमस्ति। अभिधाद्यासु विरतासु यया अपरः, परः इत्यपि भवति, अन्यः इत्येव अर्थः तत्र विवक्षितः। अपरः इति वा भवतु, परः इति वा भवतु, अन्यः इत्येव अर्थः तत्र अस्माभिः ज्ञेयः। परः अर्थः अपरः अर्थो वा बोध्यते, सा शब्दस्य अर्थादिकस्य च वृत्तिः व्यञ्जना नाम इति कारिकायाः अन्वयः। अभिधाद्यासु, अभिधा इति शब्दस्य व्युत्पत्तिं तु वयं जानीमः। अभिधीयते संकेतितार्थः यया, सा अभिधा। सा आद्या वृत्तिः भवति। आरम्भे सा एव वृत्तिः भवति। लक्षणायाः अपि पूर्वं, तात्पर्याख्यवृत्तेः अपि पूर्वम् अभिधा एव भवति। अतः सा एव अत्र निर्दिष्टा, अभिधाद्यासु इति। अभिधा लक्षणा, अभिधा लक्षणा तात्पर्याख्यासु इत्यर्थः। तत्र संकेतितार्थस्य बोधनादग्रिमाभिधा इत्यादि उक्तमस्ति खलु। तथैव मुख्यार्थबाधे तद्युक्तो ययान्योर्थः प्रतीयते, रूढेः प्रयोजनाद्वासौ लक्षणा शक्तिरर्पिता इति तत्र उक्तम्। पुनः तात्पर्याख्यां वृत्तिमाहुः पदार्थान्वयबोधने तात्पर्यार्थं तदर्थं च वाक्यं तद्बोधकं परे इत्यपि तात्पर्याख्यावृत्तिः उक्ता वर्तते। एवं एतासु शब्दवृत्तिषु विरतासु, विरतासु इति कथं? स्वं स्वम् अर्थं बोधयित्वा परीक्षीणासु। अस्य कथं तात्पर्यं ज्ञेयमस्माभिः? वयं जानीमः अभिधावृत्तिः कुत्र प्रयुज्यते? संकेतितार्थस्य बोधने एव प्रयुज्यते। प्रयुज्यते इत्यस्य अस्ति,
अस्माभिः प्रयुज्यते इति न, यतोहि सा शब्दस्य सहजा क्रिया, न तु आरोपिता लक्षणावत्। अतः अभिधा ईश्वरोद्भाविता, यतोहि लक्षणायाः निरूपणावसरे विश्वनाथेन ईश्वर अनुद्भाविता इति उक्तं लक्षणावृत्तेः विषये, तेन ईश्वरोद्भाविता भवति अभिधा। अस्मात् पदाद् अयमर्थो बोद्धव्यः इति ईश्वरसङ्केतः शक्तिः इत्येव उक्तमस्ति। तेन ईश्वरोद्भाविता सा वृत्तिः सङ्केतितार्थं बोधयित्वा विरमति। ततोऽग्रे ये अर्थाः भवन्ति तेषां बोधने सा अभिधा समर्था न भवति। एवं सङ्केतितार्थबोधने अभिधा विरमति। लक्षणा कुत्र प्रयुज्यते? यत्र मुख्यार्थवादः भवति तत्रैव लक्षणायाः प्रयोगः भवति, आरोपिता क्रिया। किमर्थं प्रयुज्यते? मुख्यार्थवादस्य समीकरणार्थं। गङ्गायां घोषः इत्यत्र गङ्गाप्रवाहः घोषस्य अधिकरणं भवितुं नार्हति इति गङ्गाप्रवाहे घोषः इति असङ्गतं वाक्यार्थं समीकर्तुं लक्षणा आगत्य गङ्गातटे घोषः इति समीकरोति। तावता तस्याः कार्यमपि समाप्तम्। मुख्यार्थवादसमीकरणं विना लक्षणायाः अन्यत् कार्यं नास्ति। तेन मुख्यार्थवादं समीकृत्य सा लक्षणापि विरमति। एवम् अभिधा सङ्केतितार्थं बोधयित्वा लक्षणा मुख्यार्थवादं समीकृत्य मुख्यभिन्नं कञ्चन अर्थं लक्षयित्वा विरमति। पुनः तात्पर्यवृत्तिः। तात्पर्यवृत्तिं भाट्टमीमांसकाः अङ्गीकुर्वन्ति इत्येतदपि वयं जानीमः। प्राभाकरमीमांसकाः तत् न अङ्गीकुर्वन्ति। प्रत्येकं पदम् एकस्मिन् वाक्ये प्रत्येकं पदस्य अर्थः पदार्थः अभिधया बोध्यते प्रप्रथमतया। तदनन्तरं तेषु पदार्थेषु परस्परम् अन्वयः भवति। वक्तृविवक्षाधीनं तादृश अन्वयः। तथा अन्वयेन प्राप्तः अर्थः तात्पर्यार्थः इति ते वदन्ति। तदपि तात्पर्यं बोधयित्वा विरमति, अग्रे न गच्छति। इतोपि वक्तुः विवक्षितः अर्थः अवशिष्यते। तस्य बोधनं कया वृत्त्या भवेत् इति चेत् व्यञ्जनावृत्त्या इत्येव तस्य उत्तरं भवति। सा व्यञ्जना शब्दस्य अर्थादिकस्य च। आदि इति शब्देन अर्थस्य, प्रकृतेः, प्रत्ययस्य, वाक्यस्य, सङ्घटनायाः, प्रबन्धस्य अपि वृत्तिः भवति। अत एव आनन्दवर्धनेन एतत् सर्वमपि निरूपितमस्ति। वर्णव्यञ्जकता, वाक्यव्यञ्जकता, पदव्यञ्जकता, प्रकरणव्यञ्जकता, प्रबन्धव्यञ्जकता, एवं सर्वमपि। अपि च उपसर्गानां निपातानामपि व्यञ्जकत्वं सम्भवति। अत एव आदिशब्दः प्रयुक्तः। प्राधान्येन अर्थे सम्भवति, शब्देपि सम्भवति, पुनः एतेषु अपि प्रकृतिप्रत्ययादिषु अपि तत् सम्भवति। यस्तु अलक्ष्यक्रमव्यङ्ग्यः ध्वनिर्वर्णपदादिषु वाक्ये सङ्घटनायाञ्च स प्रबन्धेऽपि दीप्यते इत्युक्तं। सा वृत्तिः व्यापारः। व्यञ्जना व्यञ्ज्यते अनन्यलभ्यार्थः अनया इति व्यञ्जना। अनन्यलभ्यः अर्थः इत्युक्ते अभिधया न लभ्यते सः अर्थः, लक्षणयापि न लभ्यते, तात्पर्यवृत्त्यापि न लभ्यते। अतः अनन्यलभ्यः। तादृशम् अनन्यलभ्यम् अर्थं या बोधयति सा व्यञ्जना इति अस्य तात्पर्यं वक्तव्यम्। वृत्तिभागं पश्यामः।
शब्दबुद्धिकर्मणां विरम्य व्यापाराभावः इति नया। शब्दः बुद्धिः कर्म एते एकवारं स्वकार्यं सम्पाद्य यदा विरमन्ति पुनः तेषां व्यापारः न भवति। शब्दः घटः इत्यादि शब्दः, बुद्धिः ज्ञानं प्रत्यक्षादि प्रत्यक्षम् अनुमानम् इत्यादि, कर्म यागयज्ञादीनि भवन्ति। एतेषां विरम्य स्वविषयप्रतिपादनानन्तरं यदा विरमन्ति एते पुनः तत्तद्विषयप्रतिपादनाभावः इति ज्ञेयम्। पुनः विरम्य व्यापाराभावः इत्यत्र यत्र पूर्वं प्रवर्तितं स्वकार्यं सम्पादितं पुनः तत्रैव प्रवृत्तिः नास्ति, अन्यत्र प्रवृत्तिस्तु भवेत्। एवम् अनेन नयेन अभिधा लक्षणा तात्पर्याख्यासु तिसृषु वृत्तिषु स्वं स्वम् अर्थं बोधयित्वा उपक्षीणासु विरतासु यया अन्यः अर्थः बोध्यते, यया वृत्त्या अन्यः अर्थः, अन्यः नाम अत्र अनन्यलभ्यः अन्यः अर्थः लभ्यते बोध्यते, सा शब्दस्य अर्थस्य प्रकृतिप्रत्ययादेश्च वृत्तिः। व्यञ्जन ध्वनन गमन प्रत्यायनादि व्यपदेश विषयः व्यञ्जना नाम। व्यञ्जनं ध्वननं गमनं प्रत्यायनम् इत्यादि व्यपदेशाः, व्यपदेशाः नाम इत्यादि नामभिः तत्तु व्यवह्रियते, ध्वन्यते, व्यज्यते, गम्यते, प्रत्याय्यते इत्येते शब्दाः पर्यायशब्दाः भवन्ति, समानार्थकशब्दाः। तादृशव्यपदेशविषयः व्यञ्जना नाम। तत्र व्यञ्जनायाम् अभिधा लक्षणामूला शब्दस्य व्यञ्जना द्विधा। शब्दस्य अर्थाधिकस्य इति उक्तं खलु, तत्र शब्दस्य व्यञ्जना कीदृशी इति वदति। यतोहि वयं जानीमः शब्दः अर्थापेक्षया पूर्वं भवति, शब्दस्य उच्चारणानन्तरमेव अर्थः ज्ञायते, अतः अर्थापेक्षया शब्दस्य पूर्वम् उपस्थितिः। अत एव शब्दस्य व्यञ्जनामेव प्रथमतः निरूपयति। अभिधा लक्षणामूला शब्दस्य व्यञ्जना द्विधा। अभिधामूला लक्षणामूला इति शब्दस्य व्यञ्जना द्विधा उच्यते। तत्र अभिधामूला माह। अभिधामूला व्यञ्जना कीदृशी, तत्र कीदृशः शब्दाः प्रयुज्यन्ते, यतोहि शाब्दी खलु शब्दस्य व्यञ्जना इयं, तर्हि कीदृशाः शब्दाः प्रयुज्यन्ते इति ज्ञातव्यं। तदुच्यते तेन अनेकार्थस्य शब्दस्य संयोगाद्यैः नियन्त्रिते एकत्र अर्थे अन्यधीहेतुः व्यञ्जना सा अभिधाश्रया इत्युक्तम्। अनेकार्थस्य शब्दस्य एकाधिक स्थले गृहीतशक्तिकत्वम् अनेकार्थत्वम् इत्युक्ते तत्र जानीमः वयम् अमरकोशस्य तृतीयकाण्डे नानार्थवर्गः इति अस्ति। तत्र एकस्य पदस्य अनेके अर्थाः कोशकारेण प्रतिपादिताः सन्ति। लोकस्तु भुवने जने एवमित्यादि। लोकशब्दः भुवने जने च प्रयुज्यते। भुवनमित्यप्यर्थः जनः इत्यप्यर्थः। एवम् अनेके सन्ति नानार्थकशब्दाः। तादृशशब्दाः अत्र प्रयुज्यन्ते। कुत्र? अभिधामूल शाब्दी व्यञ्जनायाम्। तदा
तत्र एकः संशयः भवति। इदानीम् उभयार्थोऽपि अभिधया एव खलु ज्ञायते। इदानीं लोकस्तु भुवने जने इत्यत्र लोकशब्दः यत्र लोकशब्दस्य भुवनमित्यर्थः जनः इत्यर्थः उभयमपि अभिधया एव। तर्हि लोकः इति कुत्रचित् प्रयुज्यते चेत् तत्र भुवनमित्यर्थः स्वीकरणीयो वा जनः इत्यर्थः स्वीकरणीयो वा इति सन्देहः भवति। तादृशसन्दर्भे अस्मिन् स्थले अस्मिन् प्रयोगे अस्य शब्दस्य नानार्थकशब्दस्य अयमेव अर्थः, अन्यः अर्थः नास्ति इति कथं निर्णयः करणीयः? निर्णयं कर्तुं कोऽपि आधारः अपेक्षते। कथं निर्णयः करणीयः इति तत्र वाक्यपदीये भर्तृहरिणा एतदुक्तमस्ति। तदेव सामान्यतया शाब्दी अभिधामूलाव्यञ्जनायां सर्वैरपि आलङ्कारिकैः तस्यैव आधारेण इयं व्यञ्जना निरूप्यते। संयोगाद्यैः नियन्त्रिते। संयोगादयः के इति अग्रे वदिष्यति। एकत्रार्थे अन्यधी हेतुः। इदानीं संयोगादिभिः एकः अर्थः नियम्यते। नियम्यते इत्युक्ते तस्मिन् प्रयोगे एकः अर्थः नियम्यते, अपरः अर्थः अवशिष्यते खलु। तस्य का गतिः इत्युक्ते सः अर्थः व्यञ्जनया बोध्यते इत्येव व्यवस्था। एकत्रार्थे अन्यधी हेतुः व्यञ्जना सा अभिधाश्रया। सा व्यञ्जना कीदृशी भवति? अभिधाश्रया भवति। यतोहि अभिधा एव खलु उभयत्र वर्तते। तस्य नानार्थशब्दस्य सर्वेषु अर्थेषु अभिधा एव वर्तते। केवलं सन्दर्भविशेषेषु एव एकः अर्थः अभिधया नियम्यते, अन्ये अर्थाः व्यञ्जनया ज्ञायन्ते। अभिधामाश्रित्यैव सा व्यञ्जना भवति इति अभिधामूला व्यञ्जना इत्युच्यते। संयोगाद्यैः नियन्त्रिते इति अस्ति। आदिशब्दात् विप्रयोगादयः भवन्ति। उक्तं हि इत्युक्त्वा सा कारिका अत्र उद्धृता वर्तते। संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिङ्गं शब्दस्यान्यस्य सन्निधिः सामर्थ्यमौचिति देशः कालो व्यक्तिः स्वरादयः शब्दार्थस्य अनवच्छेदे विशेषस्मृतिहेतवः। अत्र संयोगो नाम समभिव्याहृतपदार्थानां प्रायेण संयोगसम्बन्धः एव भवति। अग्रे यदा संयोगस्य उदाहरणम् उच्यते तदा किञ्चित् विस्तृतरूपेण वयं पश्यामः। विप्रयोगः संयोगस्य ध्वंसः। पूर्वं संयोगः भवति चेदेव तत्रैव विप्रयोगः वक्तुं शक्यते। संयोगः अन्यत्र विप्रयोगः अन्यत्र इति नास्ति। तदनन्तरम् उदाहरणं यदा पश्यामः तदा एषः अंशः अपि स्पष्टः भवति। साहचर्यं समभिव्याहृतपदार्थानां प्रायेण कर्तव्येषु सहचरत्वं। विरोधिता समभिव्याहृतपदार्थानां बद्धवैरता नाम प्राकृतिकवैरत्वम्। अर्थः नाम प्रयोजनं, प्रकरणं प्रस्तावः, लिङ्गं सम्भाव्यमानः धर्मविशेषः। अन्यस्य नाम संदिग्धार्थकशब्दभिन्नस्य शब्दस्य सन्निधिः, अव्यवधानं, सामर्थ्यं समभिव्याहृतपदार्थशक्तिः, औचित्यम्, अनुरूपता, योग्यता नाम देशविशेषः, प्रदेशविशेषः अपि तत्र कदाचित् अर्थस्य निर्णये सहायकः भवति। तथैव कालः, व्यक्तिः नाम एतत्तु लिङ्गम् इत्यपि भवति, पुल्लिङ्ग स्त्रीलिङ्ग इत्यादि तदपि भवति, स्वरादयः अपि भवन्ति। एवम् आदिशब्देन अभिनयादयः अपि गृह्यन्ते। एतैः
नानार्थ शब्दप्रयोगस्थले एकस्मिन्नर्थे अभिधा नियम्यते। तस्य उदाहरणानि दर्शयति, तद् एकैकशः पश्यामः। सशङ्खचक्रो हरिः इति अस्ति। संयोगस्य उदाहरणत्वेन एतद्वाक्यं दत्तमस्ति, सशङ्खचक्रो हरिः। अत्र हरिशब्दः नानार्थकः। अमरकोशे उक्तमस्ति, यमानिलेन्द्रचन्द्रार्कविष्णुसिंहांशु वाजिषु शुकाहि कपिभेकेषु हरिर्न कपिले त्रिषु इति हरिशब्दस्य बहवः अर्थाः उक्ताः वर्तन्ते। तर्हि सशङ्खचक्रो हरिः इत्यत्र हरिशब्दस्य कः अर्थः? एतेषु अर्थेषु कस्मिन् अर्थे अभिधा अत्र कार्यं करोति, कस्मिन् अर्थे अभिधायाः नियमनं भवति? एते सर्वेपि अभिधया एव खलु बोध्यन्ते, एते सर्वेपि अर्थाः। तर्हि अत्र कः अर्थः इति सन्देहः भवति। सशङ्खचक्रो हरिः इत्यत्र सकारः वर्तते खलु, सः संयोगपरः। शङ्खचक्रयोः संयोगः यस्य वर्तते सः सशङ्खचक्रः हरिः। तर्हि हरिशब्दः विष्णुरित्यर्थमेव ददाति। विष्णुः इत्यर्थे एव अभिधायाः नियमनम् अस्मिन् प्रयोगे भवति। तर्हि इदानीं कदाचित् अन्यः कोऽपि पुरुषः शङ्खं चक्रं च धारयति, तदा सशङ्खचक्रः हरिः इत्यनेन सः पुरुषः वक्तुं शक्यते वा तस्मिन् पुरुषे अभिधा नियम्यते इति? न। यतोहि तत्र संयोगो नाम आदर्शः कश्चन सम्बन्धः भवति। अभिधा नियामकेषु पठितः संयोगः प्रसिद्ध सम्बन्ध एव भवति। इदानीं शङ्खधारी चक्रधारी इति कः प्रसिद्धः? विष्णुरेव प्रसिद्धः। तेन शङ्खचक्रयोः संयोगः तस्मिन् एव वक्तुं शक्यते, इन्द्रादिषु वक्तुं न शक्यते। यद्यपि हरिशब्दः इन्द्रार्थे अपि अस्ति, सिंहार्थे अपि अस्ति, तेषु वक्तुं न शक्यते। अत एव रसगङ्गाधरकारः संयोगम् एवं व्याख्याति, नानार्थशब्दशक्यान्तरवृत्तितया अप्रसिद्धत्वे सति। नानार्थशब्दः अत्र हरिशब्दः, तस्य शक्यान्तराणि, शक्यं नाम मुख्यार्थः, शक्यार्थः, मुख्यार्थं विहाय अत्र यः अर्थः विवक्षितः तद् विहाय अन्ये सर्वेपि अर्थाः शक्यान्तराणि इति वक्तव्यं भवति। तेषु शक्यन्तरेषु अप्रसिद्धत्वे सति। इदानीमत्र विष्णुः इति प्रकृतं शक्यम्, अन्ये सर्वेपि शक्यान्तराणि भवन्ति, तेषु इन्द्रादिषु अप्रसिद्धत्वे सति शङ्खचक्रसंयोगः अप्रसिद्धः। तच्छक्यवृत्तितया, तच्छक्यं नाम अत्र विष्णुरित्यर्थः, तच्छक्यवृत्तितया प्रसिद्धः सम्बन्धः। तेन विष्णौ शङ्खचक्रयोः सम्बन्धः प्रसिद्धः, अतः तत्रैव संयोगः वक्तुं शक्यते, अन्येषु अर्थेषु वक्तुं न शक्यते। अनेन किं भवति? संयोगवशात् अत्र सशङ्खचक्रो हरिः इत्यत्र अभिधा विष्णुरित्यर्थे नियम्यते। तर्हि अन्ये अर्थाः अपि सन्ति खलु हरिशब्दस्य, ते कथं ज्ञायन्ते? तेषां ज्ञानं व्यञ्जनया भवति। तर्हि अभिधामूला व्यञ्जना इति किमर्थम् उच्यते? अस्मिन् सन्दर्भे सशङ्खचक्रो हरिः इत्यस्मिन् प्रयोगे हरिशब्दस्य विष्णौ नियमनम्, अन्यत्र कुत्रचित् हरिशब्दस्य अन्यः अपि अर्थः स्यात्। तस्यापि एकम् उदाहरणं पश्यामः। जानन्ति भवन्तः, तत्र रघुवंशे सिंहदिलीपयोः संवादे कालिदासः एवं वदति, नाम यदा सिंहः दिलीपस्य प्रार्थनाम् अङ्गीकृत्य नन्दिनीं त्यक्त्वा दिलीपस्य देहं खादितुं सिद्धः,
तदा दिलीपः किम् अकरोत् इत्यत्र एकः श्लोकः वर्तते। तथेति गामुक्तवते दिलीपः सद्यः प्रतिष्ठम्भविमुक्तबाहुः सन्यस्तशस्त्रो हरये स्वदेहम् उपानयत् पिण्डमिवामिषस्य। तत्र हरये देहम् उपानयत् इति हरिशब्दः एव प्रयुक्तः, परन्तु तत्र प्रकरणवशात् अग्रे विव्रियते प्रकरणम्। अभिधानियामकेषु अन्यतमं भवति प्रकरणं। प्रकरणवशात् अत्र हरिशब्दस्य सिंहार्थः न तु विष्णुरित्यर्थः। तेन अस्मिन् सन्दर्भे अस्य श्लोकस्य सन्दर्भे प्रकरणवशात् हरिशब्दः सिंहे नियम्यते, पुनः अन्ये अर्थाः विष्णुरित्यर्थोऽपि तत्र व्यञ्जनया लभ्यते। किन्तु सशङ्खचक्रो हरिः इत्यत्र हरिशब्दः विष्णौ नियम्यते, अभिधया विष्णुरित्यर्थः ज्ञायते, अन्ये सर्वेपि अर्थाः व्यञ्जनया ज्ञायन्ते। तेन किं भवति? एते सर्वेपि अर्थाः अभिधामूलाः। कथं? हरिशब्दस्य एते सर्वेपि अर्थाः अभिधया एव ज्ञायन्ते। सन्दर्भवशादेव सन्दर्भविशेषेष्वेव एकस्य अर्थस्य अभिधा भवति, अन्येषाम् अर्थानां व्यञ्जना भवति। अतः अभिधामूला व्यञ्जना इत्युच्यते। एतत्तु संयोगस्य। विप्रयोगस्य किम् उदाहरणम्? अशङ्खचक्रो हरिः। अशङ्खचक्रो हरिः इत्यत्र शङ्खचक्रयोः विप्रयोगः, वियोगः। तर्हि अस्माकं मनसि किम् उदेति इदानीं? प्रायः विष्णुः न स्यात् इति उदेति। यतोहि अन्येषु सर्वेषु अपि इन्द्रादिषु शङ्खचक्रयोः विप्रयोगः एव भवति, प्रसिद्धः। यतोहि तेषु शङ्खचक्रयोः संयोगः प्रसिद्धः एव नास्ति, तर्हि विप्रयोगः एव प्रसिद्धः खलु इति भाति अस्माकं मनसि। परन्तु अस्य विप्रयोगस्य एवं किञ्चित् वैशिष्ट्यमस्ति यत् पूर्वं यस्य संयोगः उक्तः तस्यैव विप्रयोगः वक्तव्यः। विप्रयोगः अपि प्रसिद्धे एव स्यात्। संयोगः यत्र प्रसिद्धः तत्रैव विप्रयोगः वक्तुं शक्यः। अतएव विश्लेषनियतपूर्ववर्तिनः नियतरूपेण संश्लेषस्य प्रागुक्त दलद्वयाक्रान्तत्वम् अपेक्षते इति रसगङ्गाधरकारः विप्रयोगस्य निरूपणावसरे वदति। ययोः संश्लेषः संयोगः पूर्वम् उक्तः, तत्र उक्तं खलु शक्यान्तरवृत्तित्वम् अप्रसिद्धं प्रकृतशक्यं तु प्रसिद्धम् इति। तादृश दलद्वयाक्रान्त संश्लेषः यस्य वर्तते तत्रैव विप्रयोगः अपि वक्तुं शक्यते। अतः इदानीं विप्रयोगः इति अभिधानियामकः कुत्र भवति? हरिशब्दस्य अशङ्खचक्रो हरिः इत्यत्र शङ्खचक्रयोः विप्रयोगः अपि विष्णौ एव वक्तुं शक्यते, न तु अन्यत्र। कुतः इति चेत् संयोगः तत्रैव अस्ति इति हेतोः। अत्र संयोगस्य प्रसिद्धिः आवश्यकी, न तु विप्रयोगस्य। संयोगस्य प्रसिद्धिः यत्र अस्ति तत्रैव विप्रयोगः अपि वक्तुं शक्यम्। अतः अशङ्खचक्रो हरिः इत्यत्रापि हरिशब्दस्य विष्णौ एव नियमनं भवति। अत्रापि हरिशब्दस्य विष्णुरित्येव अर्थः अभिधया ज्ञायते, अन्ये अर्थाः व्यञ्जनया ज्ञायन्ते। अग्रे साहचर्यं भवति। साहचर्यं तत्र भीमार्जुनौ इति उदाहरणं दत्तमस्ति। वस्तुतः अत्र साहचर्यम् एकस्मिन् कार्ये परस्परापेक्षित्वम् इति जगन्नाथेन उक्तमस्ति। साहचर्यं नाम अत्र भीमार्जुनौ इत्यत्र अर्जुनशब्दः नानार्थकः। अर्जुनवृक्षः इति एकः अर्थः,
पार्थः इति अन्यः अर्थः। पुनः अन्येपि अर्थाः सन्ति, नाम धवलवर्णः इत्यत्रापि कुत्रचित् प्रयुज्यते अर्जुनशब्दः। एवं बहवः अर्थाः सन्ति, तेन नानार्थशब्दः भवति अर्जुनशब्दः। किन्तु भीमार्जुनौ इत्यत्र अर्जुनशब्दस्य अर्जुनवृक्षः इत्यर्थः न युज्यते। कुतः न युज्यते? भीमस्य अर्जुनवृक्षेण सह साहचर्यं नास्ति। तर्हि केन सह वर्तते? पार्थेन सह वर्तते। अतः अर्जुनशब्दस्य अत्र पार्थ इत्यर्थः निश्चितः भवति, अभिधा तत्रैव नियम्यते। तदनन्तरं कर्णार्जुनौ इति अस्ति। कर्णार्जुनौ इत्यत्र विरोधिता। कथं विरोधिता? कर्णार्जुनौ द्वावपि एकस्मिन्नेव काले स्तः, तथापि कथं विरोधिता भवति इत्युक्ते कर्णार्जुनयोः युद्धं सञ्जातं, तेन तयोरेव वैरुध्यं भवति। अतः विरोधिता हेतोः अर्जुनशब्दः अत्रापि पार्थे नियम्यते। पुनः कर्णशब्दोऽपि अत्र नानार्थक एव। कर्णौ इत्यपि भवति, पुनः कर्णः सूतपुत्रः। किन्तु अनयोः कर्णयोः अर्जुनेन सह वैरं नास्ति, केवलं सूतपुत्रस्यैव वर्तते। अतः कर्णशब्दोऽपि सूतपुत्र इत्यर्थे नियम्यते, अभिधा तत्र नियम्यते। अत एव विरोधिता द्विविधा भवति। जगन्नाथः वदति विरोधिता प्रसिद्धं वैरम्, अपि च सः अनवस्थानं च। एवं द्वैविध्यं वर्तते विरोधितायाम्। अत्र कर्णार्जुनौ इति एकमेव उदाहरणं दत्तमस्ति प्रसिद्धं वैरम् इत्यस्मिन् अर्थे एव। तत्रापि रामार्जुनौ इत्यपि उदाहरणं भवति। रामः इति नानार्थशब्दः भवति। दाशरथिः इति एकः अर्थः, परशुरामः इति अन्यः अर्थः, बलरामः इति अपरः अर्थः, एवम् इत्यादि। परन्तु अर्जुनशब्दः अपि प्रयुक्तः। दाशरथिः इति अर्थस्तु न युज्यते रामशब्दस्य, यतोहि अर्जुनः तत्र पार्थः इति भवति, कार्तवीर्यार्जुनः इति भवति, एवमपि भवति। तेन प्रसिद्धवैरं यदा आधारत्वेन वयं स्वीकुर्मः तदा किं भवति? परस्परं वैरं तु परशुरामस्य कार्तवीर्यार्जुनस्य अनयोरेव वर्तते। तेन रामशब्दस्य अन्ये अर्थाः अत्र न अन्वीयन्ति, अर्जुनशब्दस्य अन्ये अर्थाः अपि न अन्वीयन्ति। अतः प्रसिद्धं वैरं यद् भवति रामार्जुनौ इत्यत्र भवति। अत्र तु कर्णार्जुनौ इति साहित्यदर्पणकारेण दत्तमस्ति। पुनः सः अनवस्थानरूपविरोधिता अपि उक्ता वर्तते। छायातपौ, यत्र छाया भवति तत्र आतपः न भवति, यत्र आतपः भवति तत्र छाया न भवति। एवं छायातपौ इव सः अनवस्थानमपि विरोधिता वर्तते। तस्य उदाहरणं तु अनेन न दत्तं साहित्यदर्पणकारेण। पुनः अग्रे अर्थः। अर्थशब्दस्यापि बहवः अर्थाः उक्ताः सन्ति। अर्थोऽभिधेयरैवस्तु प्रयोजननिवृत्तिषु इति। एतेषु अर्थेषु अत्र अभिधानियामकत्वेन सः एव अर्थः स्वीक्रियते यः प्रयोजनरूपार्थः। प्रयोजनमेव अत्र अर्थशब्देन उच्यते। कथं? स्थाणुं वन्दे इति अस्ति।
स्थाणुशब्दः नानार्थः, शिवः इत्यपि अर्थः, शुष्कवृक्षः इत्यपि अर्थः। तेन स्थाणुं वन्दे इत्यत्र शुष्कवृक्षस्य नमस्कारकरणे किमपि प्रयोजनमस्ति वा इति चिन्तनीयं नास्ति, किन्तु शिवस्य भजनेन मुक्तिः लभ्यते। तेन मोक्षरूपप्रयोजनमुद्दिश्य वन्दे इति प्रयुज्यते। अतः स्थाणुशब्दस्यार्थः अत्र शिवः एव, मोक्षरूपः अर्थः अत्र स्थाणुशब्दस्य अभिधां शिवे नियमयति। अग्रे प्रकरणं नाम वक्तृश्रोतृबुद्धिस्तथा इति भवति। नाम वक्ता अपि जानाति, पुनः श्रोता अपि जानाति, सर्वं जानाति देवः इति अस्ति। देवः इत्यस्य राजा इत्यपि अर्थः, सुरः इत्यपि अर्थः, विष्णुः इत्यादि देवाः इत्यपि अर्थः भवति। किन्तु अत्र राज्ञः पुरतः स्थित्वा कश्चन वदति सर्वं जानाति देवः इति। वक्ता अपि जानाति, राजा अपि जानाति, माम् उद्दिश्यैव एषः देवशब्दं प्रयुक्तवान् इति। तेन तत् प्रकरणं वक्तृश्रोतृबुद्धिस्तथा। तेन भवान् इत्यर्थे देवशब्दः अत्र प्रयुक्तः वर्तते तेन। अग्रे लिङ्गं नानार्थपदशक्यान्तर औरत्तिः एकशक्यगतः साक्षात् शब्दवेद्यो धर्मः लिङ्गम् इति उच्यते। इदानीं कुपितो मकरध्वजः इति प्रयोगः अस्ति। मकरध्वजशब्दः नानार्थः। तत्र समुद्रः इत्यपि अर्थः, कामदेवः इत्यपि अर्थः। तर्हि कुपितो मकरध्वजः इत्यत्र कामदेवः विवक्षितो वा मकरध्वजशब्देन समुद्रः विवक्षितो वा इति जिज्ञासायां कुपितः इति उक्तमस्ति। कोपः चेतनानां धर्मः भवितुमर्हति। समुद्रः अचेतनः, कामदेवः चेतनः। अतः अत्र मकरध्वजशब्दः कामदेवे एव अभिधां नियमयति। पुनः देवः पुरारातिः इति अस्ति। अन्यशब्दसन्निधिः इत्यस्य एतदुदाहरणम्। पुरारातिः नाम त्रयः राक्षसाः पुररूपेण वर्तमानाः आसन्, तेषां हननं कृतवान् शिवः। तेन पुरारातिः, पुराणां नगराणाम् अरातिः वैरी इति व्युत्पत्त्या राजनि अपि भवति। तर्हि अत्र राजा विवक्षितो वा पुरारातिः नाम शिवः विवक्षितो वा इत्युक्ते राजा देवः न भवति खलु, शिवस्तु देवः भवति। अतः देवः पुरारातिः इति देवशब्दस्य सान्निध्यात् पुरारातिशब्दस्य अभिधा शिवे नियम्यते। अग्रे सामर्थ्यमिति अभिधायाः एकः नियामकः वर्तते। सामर्थ्यम् इत्युक्ते अत्र औचित्यमित्येव अस्माभिः औचित्यापेक्षया कारणता इति वक्तुं शक्यते। मधुना मत्तः कोकिलः इति अस्य उदाहरणं भवति। मधुना मत्तः पिकः इति। अत्र मधुशब्दः नानार्थः। वसन्तः भवति, पुनः मद्यमपि भवति, सुरा। तत्र कोकिलमदजनकता मधुशब्दस्य वसन्ते एव अभिधां नियमयति। तर्हि मद्यमित्यर्थः कथं न भवति इत्युक्ते यदि मानवाः मद्यपानेन मत्ताः भवन्ति तर्हि कोकिलः न भवति वा, पिकः इति कश्चन प्रश्नः अत्र उदेति।
किन्तु कोकिलमादने वसन्तमासस्य विशिष्टं कारणत्वमस्ति। अत्रापि प्रसिद्धिः एव नियामकं भवति। अत एव अत्र मधुशब्दः वसन्ते नियम्यते। अग्रे औचित्यम्, औचिती इत्युच्यते। औचित्यम्, औचित्यस्य पातु वो दयितामुखम् इति उक्तमस्ति। उदाहरणम्, अत्र मुखशब्दः नानार्थः। आननम् इत्यपि एकः अर्थः भवति। पुनः साम्मुख्यम्, आभिमुख्यम् इति उच्यते खलु अस्माभिः। साम्मुख्यम्, दयितामुखं वः पातु इत्युक्ते दयितायाः मुखं नाम दयितायाः आननं पातु इति तु न सङ्गच्छते। आननेन कथं त्राणं शक्यते? किन्तु साम्मुख्यं, सा यदि अभिमुखी भवति तर्हि एव त्राणं, रक्षणं भवति। अतः पातु वो दयितामुखम् इत्यत्र मुखशब्दस्य साम्मुख्ये अभिधायाः नियमनं भवति। अग्रे देशः। इदानीं विभाति गगने चन्द्रः इति अस्ति। चन्द्रः नाम राजापि भवति। किन्तु प्रसिद्धः चन्द्रः गगने। तेन गगने इति देशवाचकशब्दः अस्ति। गगनरूपदेशः उक्तः इति हेतोः चन्द्रशब्दः शशिनि नियम्यते। अग्रे कालः। कालः अपि नियामकः भवति। कथं? निशि चित्रभानुः इत्यस्ति। चित्रभानुशब्दस्य अर्थद्वयम्। सूर्यवह्निः चित्रभानु इति कोशे उक्तमस्ति। सूर्यः अपि अर्थः, अग्निरपि अर्थः। अत्र निशि चित्रभानुः इति उक्तमस्ति। निशि इति कालवाचकशब्दः प्रयुक्तः। निशि रात्रौ सूर्यस्तु न भवति। अतः निशि इति कालवाचकशब्दप्रयोगात् चित्रभानुरिति शब्दस्य अर्थः अग्नौ नियम्यते, न तु सूर्ये। व्यक्तिः। अग्रे व्यक्तिः नाम इदानीं पुल्लिङ्गं, स्त्रीलिङ्गं, नपुंसकलिङ्गम् इत्यादि यद् भवति तत्। भाति रथाङ्गम् इति अस्ति। रथाङ्ग इत्यस्य पक्षी इत्यपि कश्चन अर्थः वर्तते। किन्तु अत्र भाति इति उक्तमस्ति, रथाङ्गम् इति उक्तमस्ति। नपुंसकलिङ्गप्रयोगः। अतः रथाङ्गम् इति चक्रम् इत्यर्थे नियम्यते अभिधा। पुनः स्वरादयः इत्युच्यते। स्वरः उदात्त अनुदात्त स्वरिताः स्वराः भवन्ति। तेपि अभिधायाः नियामकाः भवन्ति इति उच्यते। किन्तु स्वरः नियामकः भवति वेदेषु एव इति कश्चन अभिप्रायः अस्ति। अस्मिन् विषये विश्वनाथः किं वदति? काव्यमार्गे स्वरो न गण्यते इत्यादि अभिप्रायः अपि वर्तते। मम्मटाचार्यः अपि वेदे एव इत्येव वदति स्वरः। तर्हि केवलं वेदे एव प्रयुज्यते वा अथवा काव्येषोऽपि अस्य अभिधानियामकत्वम् अस्ति वा न वा इति कश्चन विशेषविचारः भवति। दीर्घः कश्चन विचारः, सोदाहरणं द्रष्टव्यमस्ति। अतः एष विषयः अस्माभिः अग्रिमपाठे विव्रियते। धन्यवादाः समेषाम्।